देवसविदः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनती देव्यागात् గౌరవనీయులైన ముఖ్యమంత్రి గారు మహాస్వామి వారి ఆశీస్సులు అందుకుంటున్నారు. धोर्पतितं धोर्वयं वयं धोर्वामः धूपमाघ्रापयामि ॐ साज्यं त्रिवर्ति संयुक्तं वह्निना योजितं मया गृहाणमङ्गलं दीपं त्रैलोक्यतिमिरापहं भूमिदेव्यै नमः दीपं दर्शयामि धूपदीपानन्तरम् आचमनीयं समर्पयामि नैवेद्यं भूर्भुवः सुवः देवसवितः प्रसुवा सत्यं त्वर्तेन परिषिञ्चामि अमृतं भवतु अमृतोपस्तरणमसि ॐ प्राणाय स्वाहा अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ